अथ श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां प्रथमद्यां हस्तिनादप्रमोदिनीं श्रियं देवीं पुह्वे श्रीमादेवी सुतां कामशोष्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सदां पद्मवर्णां तामिहोपक्वे श्रियं चन्द्रां प्रभासां यस्याज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोद्बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवशखः कीर्तिश्च मनिनासः प्रादुर्भूतोऽस्म राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिवासां मलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्नमेद्गृहात् गन्धद्वारां नुरादर्शां नित्यपुष्टां गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वे श्रियं मनसा काममागूतिं वाचस्सत्यमसीमहि पशूनां रूपमन्यश्च मये श्रीसरितामिषः कर्दमेन प्रजाभूता मयि शम्भवग्रदमः श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रन्तुसिग्धानि चिक्लीतपसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यः शुचिप्रेतो भूत्वा जुह्यादाजमन्वहं सूक्तं पञ्चदशसञ्च श्रीकामः सततं जपेत्। अथ श्रीलक्ष्मीसूक्तं पद्मानने पद्मविवद्वत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनूनुकूले त्वत्पादपद्मं मयि सन्निधस्व पद्मानने पद्म ऊरू पद्माक्षि पद्मसंभवेत् तन्मे भजसि पद्माक्षी येन सौख्यं लवाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे सुतां देहि सर्वान् कामाश्च देहि मे पुत्रपौत्रधनं धान्यमृतश्वासुततीर्थं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसोः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैयनते यशोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनाः न क्रोधो न च मात्सर्यं न लोभो नाशवामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूर्यजापिनां सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकृप्रसीद वह्यं विष्णुपत्नीं च मां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्तमश्रीदश्चिक्लीति विश्रुता तस्य श्रीपुत्राश्च मये श्रीर्देवतावता ऋणरोगादिदारिद्र्य पापक्षतमृत्युभः भयशोकमनस्तापा निश्चन्तु मम सर्वदा श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात्पवमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घमायुः श्रीश्च ते लक्ष्मीश्च पुत्र्या बहोरात्रे नक्षत्राणि रूपमश्विनो व्यात्तं विष्णन्निखाणामुं मयिखाण सद्बलोकं मयिखाण।